प्रणो देवी बृहस्पतिवाजेभिर्वाणीपदे धीनामविन्द्रियवदो श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। नोरीरिशोमापराधाः तेन सपत्नाः प्रेममन्विन्द्राग्निद्गावो वातामयेतान् पतवो रुद्रादित्याव परिस्पृशन्मो प्रत्येक्तालपतिरागमकन् हर्वाचरिन्द्रहमतो हवामहेजो विद्यादिस्परिष्टः किमन्नो यज्ञं विहवेर्गस्वास्य कुर्मो हरिवो वेदिरन्वा देवीं वागवदेवास्तां विश्वरूपा परमो वन्दे तानो मन्त्रे समोज्यन्तुहाना वेदुर्वागस्मानमरुत्सरेतु अयं मुहूर्तस्तु मुहूर्तो अस्तु एतत्सु मुहूर्तकाले सूर्यादीनां ग्रहाणामत्यन्तानुकूल्यता फलसिद्धिरस्तु तच्छयो रावणीमहे गातुं यज्ञाय गातुं यज्ञपदगे देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातुमेषकम् शन्नो अस्तु द्विपदे शन्नोरुष्पदे ॐ शान्ति शान्ति शान्तिः। ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्नेत्राः श्रीरङ्गैः स्वशेव देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्य पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो हरिन्द्रनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। नमो ब्रह्मणे नमो प्रकृते नमः पृथिव्यै नमो ओषधीभ्यः नमो वासे नमो वाचस्पतये नमो विष्णवे महते करोमि। ॐ शान्ति शान्ति शान्तिः। शन्नो मित्रश्चं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवदो तद्वक्कारमवदो अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ओम स्वस्तया रन्दाक्षमरिष्टवेन महद्भूतं वायुसं देवतानाम् असुरकविन्द्रारकं समत्सो बृहद्दशो नाम विवारुहेमा अम्भोमुजा माङ्गिरा कृण्यं च स्वस्त्या त्रयं मनसाग्राज्यं प्रयाणाय शरणं प्रवर्ते स्वस्तितं भागयित्वदायन्नो अस्तु। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। मंगलमूर्तये नमः। अविघ्नमस्तु। शुभकष्टेकदन्तष्टकविदो गजगन्निकः धूमकेतुगणाध्यक्षोवारचन्द्रो प्रवेशे निर्गमे परधरत्नैवं शिशिवर्णं चतुर्भुजं अभीप्सिद्धार्थसिद्ध्यर्थं पूजितो यस्सुरासने सर्वदा सर्वगा ईशो नास्ति तेषां मङ्गलो भगवान् मङ्गलाय नमस्तेषां तेस्तेषां कृतस्तेषां वराभवः आपदामहत्तारद्धातारं सर्वसम्पदां श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्येष्मे सत्त्वाद्धसाधिन्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। श्री लक्ष्मी नारायणाभ्यां महादेश्वराभ्यां नमः हिरण्यगर्भाभ्यां नमः वरुन्द्राभ्यां नमः अरुन्धति वसिष्ठाभ्यां नमः सीतारामचन्द्राभ्यां नमः इष्टदेवताभ्यो नमः देवताभ्यो नमः रामदेवताभ्यो नमः देवताभ्यो नमः आदित्याय नवग्रहेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो वेदविद्भ्यो नमो नमः। नमस्कारं कृत्वा आचम्य प्राणायाम्या ओम आज्ञा ओम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा स्तंभक्षाज्ञा आज्ञा ओम केशवाय स्वाहा आज्ञा ओम केशवाय स्वाहा नहीं तुम्हें सब
नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अदोक्षराय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपैन्द्राय नमः हरै नमः श्रीकृष्णाय नमः श्रीकृष्ण परमात्मने नमो नमः। ओम उत्तिष्ठन्तु भूतविशाचाः एते मुनिबालकाः एतेषां विरोधेन ब्रह्मकर्म समारमे पूजा कर्म समारमे गणपस्य परब्रह्मादि परमात्मा देवता देवी गायत्री मंत्रः प्राणायामे विनियोगः ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यं सर्ववरेण्यं भगवो देवस्य धीमहि धियो यो नः प्रचोदयात् ममा भूज्योतिरसोमृतं ब्रह्मभूर्भुवस्वरो अक्षरादिब्रह्माण्डनायकस्य वेदवेदात्मकस्य जगत्कुटुम्बिनः जगद्रक्षणार्थम् अवतीर्णस्य लोककल्याणार्थं लोकसंरक्षणार्थं यजमानस्य शुभाभ्यां शुभे शुभमङ्गले मुहूर्ते ब्रह्मणः श्रीपदाब्धिः श्री वेदवराहनिर्मी वैवस्वतमन्त्रे कलिगे कलिप्रथमजन्मे भरतवर्षे वरदण्डजम्बूद्रवेन्दकारण्यदेशे गोदावर्याः दक्षिणे तीरे शालिवाहन्ते बौद्धावतारे रामक्षेत्रे भाग्यनगरे प्राचीनरामायणे अस्मिन् वर्तमाने प्रभादेशीलं पत्राणां मध्ये स्वस्ति श्री चैत्रमासी शुक्लपक्षे अत्यायिन्दु पाड्यम्याम् अद्यवासरे भौमवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्णयं ग्रहविदोषेतायां शुभविधौ श्रीमान् श्रीमः गौतमपुत्रो भवस्य अनन्ताचार्यनामधेयस्य सकलानाम्नि सद्भगवती समेतस्यानुरुद्धामधेयस्य सहकुटुम्बानां सपरिवाराणां जनकगोत्रस्य रमेशनामधेयस्य धर्मपत्नी समेतस्य सहकुटुम्बानां जनकगोत्रस्य सपत्नीनामधेयस्य धर्मपत्नी समेतस्य सहकुटुम्बानां सनातनगोत्रस्य जानकीरामनामधेयस्य लक्ष्मीनाम्नि सद्धर्मपत्नी समेतस्य सहकुटुम्बानां भारद्वाज गोत्र हरिनामधेयस्य सहकुटुम्बानां वशिष्ठ गोत्रोत्पन्नस्य अवनेशगोत्रोद्भवस्य राघवेन्द्रनामधेयस्य धर्मपत्नी समेतस्य सहकुटुम्बानां श्रीवत्सगोत्रस्य चक्रेश्वरनामधेयस्य धर्मपत्नी समेतस्य सहकुटुम्बानां गौतमस्य गोत्रस्य नारायणचार्यनामधेयस्य धर्मपत्नी समेतस्य श्रीनिवासचार्यनामधेयस्य सहकुटुम्बानां काश्यपस्य गोत्रस्य कल्याणचार्यनामधेयस्य सहकुटुम्बानां मासन्तकुल गोत्रोद्भवस्य रामचन्द्रनामधेयस्य धर्मपत्नी समेतस्य सहकुटुम्बानां वसिष्ठगोत्रोद्भवस्य बालचन्द्रनामधेयस्य धर्मपत्नी समेतस्य सहकुटुम्बानां समुद्रालगोत्रोद्भवस्य आदित्यागमनकालोद्भववीणापरिहारार्थं जन्मनि पूर्वजन्मनि जन्म जन्मान्तरेषु सर्वपापनिवृत्त्या भाग्ये कुलकौमारे वाग्धकेषु जागृतसुप्त अवस्थासु प्रकाशे ज्ञानतः अज्ञानतः प्रजाकृतसमस्तदुर्क्षेत्राणां ऐहिकाञ्चितसुखभोगदेवैः प्रभुरामदेवता प्रीत्यर्थं संवत्सर प्रथम दिवसे रामचन्द्रस्वामिदेवतास्य परिवारसहित सीतारामचन्द्रस्वामिदेवता प्रीत्यते वसंत नवरात्रि आरंभ समय सुमुहूर्त समय ब्राह्मण अन्योन्य सायन ब्राह्मी मुहूर्त समय ब्राह्मण द्वारा संकल्पित प्रातः काल षोडशोपचार पूजनाख्यम अभिषेकाख्यम कर्म करिष्ये तरंग कलश आराधन करिष्ये कलशानि कादच बिंदे को बस प्रायश्चित पेट कलशं गन्धपुष्पाक्षते रभ्यच्च ओम कलशस्यं हि विष्णु कंठे रुद्रसमाश्रितः मूले रुद्रसितो ब्रह्मा मध्यमात्मनासुदाः सागरसमये सप्तद्वीवा वसुधरा यजुर्वेद सामवेदो अथर्वणः सीता सर्वे कलशा सुसमाप्तः तत्र गायत्री सावित्री शान्तिमुष्टि गणेशः अक्षरवेशनविचे ये जयमुनि बगोदावरी सर्वदे सिन्धु कावेरी जलेस्मिन् सन्निधिं कुरु कावेरी तुंगभद्रा च कृष्णवेणी जगौतमी भागीरथीति विख्याता पंचगंगा प्रकीर्तिताः नील बोस्कोरी आशंका पर नील प्रोक्षित को देव दिया नी पे शेखर बाबा देवं संप्रोक्ष स्थलं संप्रोक्ष आत्मानं संप्रोक्ष पवित्र पवित्र वा सर्वावस्थानिरोधवा स्मरे पुंडरीका क्षम समयते इसको तवान्याभ्यन्तरश्री सर्वाणि स्थलानि शरीराणि शुचिनी भवन्तु आगमार्थं दुर्वाणां मुखनार्थं दुराक्षतां पूर्वे गन्धारं देवतां
पूजनीय देवता ध्यानो ओम गणपतिं भवामहे कविं कवीना उपविष्टाः जयशलादं ब्रह्माणां ब्रह्मणस्पदाः शुद्धं देवस्य रसादनो सिद्धि बुद्धि सिद्ध श्रीमन्महागणाधिपतये नमः सा प्रार्थना पूर्वक नमस्कार समर्पयामि ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं श्रीशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं लोकभिर्ध्यानगम्यं वन्दे विष्णुं भवभयानं सर्वलोकैकनाथं मेघस्यां वीरकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेदं पुण्डरीकायिताक्षं विष्णुं वन्दे सर्वलोकैकनाथं रामाय भद्राय रामचन्द्राय वेरसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराघवं दशरथात्मजप्रणीयं सीतापतिं रघुनाथयरत्नदीपम् आजानुबाहुबलविन्दनायिताक्षं रामं निशाचकरविनाशकरं नमामि उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहभीषणभीषणमाम्यहम् अनन्तानन्ददेवीशानन्दवरदायिका अनन्तदुःखनाथाय अनन्ताय नमो नमः परिवार समेत श्री प्रभुरामचन्द्राय नमः ध्यायामि ध्यानं समर्पयामि ओम सहस्रशीर्षा पुरुषसहस्राक्षसहस्रपादे सर्वोऽयं विष्णुदासवार्तरक्षुकशामुलौ श्री परिवार समेत रामचन्द्र परब्रह्मणे नमः ध्यायामि ध्यानं समर्पयामि पुरुषे वेदं सर्वं यद्भूतं यच्छवव्यं उदामृतस्येकानाय गन्नेनादिनोहरे परिवार समेत रामचन्द्र परब्रह्मणे नमः आसनार्थी नवरत्न खचित सिद्धासनार्थी मे अक्षतां समर्पयामि एकावारस्य महिमादौ ध्यायावशपुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे वाक्यं समर्पयामि त्रिपादोर्ध्वोदे पुरुषं पादोऽस्य भवत्पुनः ततो विश्वं वक्रामसाधनानकरे अभेत् श्री रामचन्द्र परब्रह्मणे नमः हस्तयोः अयं समर्पयामि तस्मात् विराजो हरिपुरुषः तु अत्यरिष्टदवस्तात् भूमिमधो पुनः मुखेषु शुद्ध आचमनीयं समर्पयामि यत्पुरुषेण हर्षः देवायिकमतस्पदा सन्तोष्यासीतार्थं क्रीत्मैश्वरद्धमि पदारिकस्थानम् ॐ आपोहिष्टामि भवः कालपूज्ये तथातन महीरणाहि रक्षते यो वश्वतमोरसः यस्य वायुगणः कुसुदेव वातः तस्मान् कमावः यस्य क्षयाय जनवः आपो जनयथा जनः अपकर्षकस्नानं समर्पयामि श्रीरामचन्द्र परब्रह्मणे नमः दिग्विजय रामचन्द्र देवताभ्यो नमः परिवार समेत रामचन्द्र परब्रह्मणे नमः इति मरा अपकर्षकस्नानं समर्पयामि मलापकर्षकस्नानं समर्पयामि शुद्धाचमनीयं समर्पयामि शुद्धाचमनीयं समर्पयामि अयादि पञ्चामृतस्नानम् ओमाप्यायस्तुतवेर्वेषतस्तोमस्मियं भवावारस्य लिङ्गते ओम आप्यायस्तुतवेर्वेषतस्तोमस्मियं भवावारस्य लिङ्गते समर्पयामि
तपोवासिष्ठो महान्वन्वामहीरणवापोरजन्धन्दावः तद्गोविर्वाहेक्षते समुद्रोऽप्सुमां जयविष्टम्बोधरणो दिवः गोपवित्रया स्मयोः अचिकृतत्प्रसादं महान्वितो दर्शनः ॐ सूर्येण वर्तते गिरस्तं दोरधामर्पच्यन्ते अविद्युवाः याभिर्मदा यशम्बासे तद्वामगाय विश्वय वृत्तमेमहे तवप्रस्थयो महीः अस्मुग्धन्द्रेवतस्वस्वानय पर्जन्यो वृष्टिमामीव दोषायिन्दोषाक्षस्वाभासाहुता आत्मा यज्ञस्य पूर्यः एष देवोमर्तः पर्णवीरवीरवीरे अपितॄणान्यासनम् एष देवो विपाकरोति फलामुदावधे पवमानोदाभ्यः एष देवो विपञ्चविपवमानोदायुभिः हरिद्वाजाय मृत्यते एष विश्वानिवार्याशूरोरण्यवसत्वाभिः पवमानश्रास्ते एष देवोरधर्यति पवमानयसते आविष्णुनोदिवक्वनम् एष विप्रैरविष्टुतोपो देवो विगाहते जगद्रत्नाय दार्शे एष दिवंविदावितिरुदगांसदारय पवमानः कनिकटुद एष दिवंव्यासरत्तिरुदगांसस्कृतः पवमानसत्फलः एष पत्नेर्निधर्मराजे ऊरेवेत्तसुतः हरिपवित्रये अर्चते एष उस्य पूर्वव्रतोजज्ञानोदनिर्निशाः धारयावोदेशुतः शनाः सोमदेशिकपवनमानमहिश्रवाः अथानो वत्सरस्वते शनार्ज्योतिस्तनः स्वार्विश्वान् सोमसौभागा अथानो वत्सरस्वते शनारक्षामुदकरुपसमृतो गृहे अथानो वत्सरस्वते पवितारपुदितरसौमिन्दाय पातवे अथानो वत्सरस्वते ॐ सूर्येनापरितवक्रतुरातभोदिवेः अथानो वत्सरस्वते तव कर्माणभोदिवेर्जोपश्येम सूर्यम् अथानो वत्सरस्वते अभ्यर्स्वान् सोमत्रिपरः अथानो वत्सरस्वते अभ्यार्षाणावच्युतोरयं समत्सुसासैः अथानो वत्सरस्वते मा यज्ञेराविर्धन्पवमानमित्रं मनि अथानो वत्सरस्वते स इन्नक्षत्रमश्विनमन्दो विश्वामिवावरा अथानो वत्सरस्वते समिद्धो विश्वतस्पतिपवमानो विरार्थे प्रियङ्गिराग्रैकनुदा पवमानशृङ्गेशान् वर्षते अन्तरिक्षेत्रधारणद येऽन्यः पवमानवैर्विदाद्विद्यमान उदोर्धराग्रोरधा वैप्राचीनमोरधा पवमानसृणैः देवेषु देवय्यते उदादेव्यदेवरद्वारो देवीः रण्यैः पवमानेन्दुष्टुताः उभा देवान् रक्षता होतारा देव्या हुवे पवमानेन्द्रवृषाः भारती पवमानसरस्वतीयामहि मन्नो यज्ञमागमन्दितो देवी सुरेशतः कष्टान्मग्राङ्गोपाम्बूरो यावाहुवे इन्द्रेन्द्रवृषारि पवमानः प्रजापतिः वनस्पतिं पवमानप्रधानमन्दिरालय सहस्रवर्गं हरितं राजमानवहिरण्यं विश्वे देवात्मः पवमानस्यागदा वायुबृहस्पतिस्तूर्योऽग्निन्द्रसरोषतः मन्द्रया सोमरालय व्यापोसदेवयोः अभ्यो वारे स्वस्मयोः अवित्यं मध्यं मतमिन्द्रमिन्द्रेतिक्षरा अभिवाचिनोर्वतः अवित्यं पूर्वं मतं स्वानवाशपवित्रः अभिवाचमुदश्रवः अनुद्रप्सा सैन्दवापोरप्रभताः सन्न पुराणा इन्द्रावासदा यमत्तयो वाजिनं मृगन्दियोषनोषा परेक्रियन्तमत्ताविं अङ्गोभिर्वशा नवरसम्पदाय देववीतये सुदम्बराय संरूजा देवो देवाय धारयेन्द्राय पूजसुतः पुरोरस्य दीपयत आत्मा यज्ञस्य रौद्या शिवानपवरेतः तत्तं निपादिकाव्यम् एवापूरानयेन्द्रयमृगम्बरिष्टवीतये वहाचित्रिशेखराः असुक्रमिन्दवः पदाधर्मन्तरस्य निदानास्य योजनम् तदारामतोऽग्नियो महीरपोविकादे अविह विश्वन्याः तैजोवाचोऽग्नियोषावरकृतुने तद्माविधत्वफलः पर्यत्ताव्याकविरुण्णावधानो वर्षति सरौ वाजीशीदासति पवमानो अविस्मृतो विशोराजे वसीदति तदी बृण्वन्ति वेदसाः अद्योपारे परिप्रियो हरिर्वने सीदति देवो वनस्पते मति सवायुविन्द्रमश्विना साकं वनेन गच्छति शरायोस्धर्मभिः आमित्तावुणावकं मदः भवन्तु उर्वयाः विधानास्यक्मभिः अस्मभ्यमुरोरसीरेमधो वारस्सातये यवो वसूनि सञ्जितम् एते सोमाविप्रियमिन्द्रस्य काममक्षरन्न पठन्तोऽस्य वीर्यम् पुराणास्य मुषुदो गच्छन्तो वायुवश्विनः तेनो धान्तु वीर्यम् इन्द्रस्लोकराजसेवनारोहार्ति चोदया उतस्योनिमासम् मृजन्त्वा रक्षिपो हिन्वन्ति जप्तधीरयाः अनुप्रामारिषो देवेभ्यः स्वामदायकं सुजानमतिमेष्याः सङ्गोभिर्वाचयामसि पुराणकलशेष्वावस्त्रान् दृशोरिः परिगव्यान् निर्पिता भगोन आपवसुरहि विश्वापदृशाः सिन्धोषकायमाविशा पुरुषञ्जवपरिद्रवतिन्दं पृथिव्यानि सहोरसो पृथुदाः दुरक्षरर्वामेन्द्रापीतो सर्विदं पक्षिमैप्रयामिषम् परिप्रियादिवक्कविर्वयासनत्यो हितः सुभानो याति कविक्रतुः प्रत्यक्षयाय पन्नसेतादिष्टो दृहे वीत्यरहितनिश्चया सुनर्मादराजरिजातुरादेवरोदेद महान्मयी ऋतावृधाः सप्तधि दिवे दुरद्योन्द्रद्रुहाः
यायकमक्षिबाहुः ताभिसन्तमश्रुतं महेविवानबाहुः इन्दो मिन्द्रदवोरदे अभिवन्दिरवर्ति सप्तपश्यति वावैः त्रिविर्देवीना दर्वेद अवाकल्पे जुनस्तमस्मां सोमयोत्या तानी गुणागङ्गरः नूरव्य सेनवीयसे सूक्ताय धातापदः रत्नवद्रो जयर्कः भवमानमयि सर्वगावशौराधीनवद रामेधावसरा स्वाहा स्वानासोरथायवार्वन्तो रश्रवस्यवाः सोमासोराय क्रमुः निर्माणासोरथाय धनुरेवस्योः करालकारिणानुवा दागारोनप्रसिद्धिविस्तोमासो गोपीरचते यज्ञशक्तिधातुभिः परिसुवानासैन्दवमदायवर्हणागिरा सुतारसन्धिधारव्या आपानासोऽस्वजनन्तवस्तोभगम् सूरा आन्वन्वितन्वते अपद्वारामदीनां तत्तारन्वन्तिकारवाः विष्णुरसायवाः समीचीना असायतेसो होतार सत्प्रजामयः पदमेकस्मिप्रतः नाभानाभिन्नारसूर्यरचा कवेरवत्तमातुहे अभिप्रिया दिवस्पदमद्भुरिविवाहितं सूरः पश्यतिक्षसा उपास्मै गायितनः पवमाना हिन्दवे कविदेवां यक्षते अभिदेवदोराभ्योद्रौमानश्रुयुः देवं देवाय देव्युः शनः पवस्रङ्गवे षण्णाय पर्वते नौनारिन्दोषादेभ्यः बप्रवेद सुतावशरणाय दिवस्पृशे सोमाय गाढवक्षदा हस्तच्युते विरक्ते सोमं पुनीता महावादावदामदो नमसे दुपसेदरत्निरविश्रीणिता इन्दुविन्द्रेदात्मा अमित्रः विजयषणिपसुसोमशङ्कवे देवेभ्यो अनुकामकृता इन्द्राय सोमपाताय यमदाय परिष्यते मनश्चिन्मनसत्तेः भवमानसवीर्यं सोमवैरिणः इन्दुविन्द्रेण वयुजा सोमासुकमिन्दावसुतावदस्नापरे इन्द्राय मुदोवत्तमाः अभियुक्तानुसृतगावो वत्सन्दमात्राः इन्दौगोवत्सवितये वदच्युच्चेशालने सिन्धो रोर्माविपक्षितः सोमो गौर्यनिश्चितः दिवो नाभाविचक्षणोऽभ्यो वार्ये मह्यते सोमो यस्वकदुःखभिः यस्सोमःकलशेष्वावन्तपवित्राहितः तविन्दुपरियश्वते प्रवाचमिन्दूरिषितसमुद्रस्यादि विष्कवे निर्मङ्कोशं वरुषुतं चित्तस्तोत्रवनस्पतिर्धीनावन्तस्य वर्तुकाः निर्माणो मानुषायुगा अभिप्रियादिवस्पदा सोमो निर्माणो वर्षति विप्रसदारया कविः आपवमाधारयेन सहस्रावर्णसम् अस्मेन्दो स्वाभुवम् ऋचोक्षरे फलमेभ्यो मन्नस्मिन् देवारि विश्वेन सेतुः यस्कन्दवेद किमुजाकारिष्यते इत्यविरुष्टा इमे समास्ते पवमानसूक्ते प्रथमोऽध्यायः समाप्तः। रामचन्द्राय रत्नमम ओम हिरण्यवर्णां धरणीं सुवर्णरसजां चन्द्रावरणै लक्ष्मी जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्दयङ्गामश्वपुरुषाणः अश्वकूर्मामृतपत्यां मत्स्यनारप्रबोधिनीं श्रियं देवीं पुष्पके श्रीर्मा देवीं विदां आंसो स्मितावृण्यं प्राकारामार्द्रान्द्रन्ति धृतां द्रवयन्तीं परमेष्ठां मद्वर्णां योपपके श्रियं चन्द्रां प्रभासाय शाब्दन्तीं श्रीलोके देवृत्तामनानाम् आं पत्नीमेव शरणं प्रपद्ये लक्ष्मीर्निर्दास्वामणे आदित्यमणे नमसोर्यापवनस्पतिस्वरक्षोरविद्वः तस्य फलान्नवदान्तं भाग्यान्तायाश्च भाग्या लक्ष्मीः उभयगवान्यसगद्गीर्दशमयनाथः रामोसोसराश्रेष्मद्गीर्दनत्तन्द्रामे तत्प्रभासामराज्येक्षां लक्ष्मीर्नाश्याम्यम् अभूतिमसर्वचित्तसदातनिर्वेकाल यन्नद्वारान्द्रावशामित्तपुष्टां दरीशनीं ईश्वरीं नर्मभुगानान्तायोपपये श्रियं मनदर्कावाकोरिम्मालस्यवसीमहि भुगावरुमण्डसमेशेषदायकः कर्णमेन प्रजाभुगामयसन्मकर्णमा शिवं वासयने कुले मातरं पक्वान्नीं आवस्त्रिन्दुष्निधानिधिक्लेदवसमेग्रहे युदेवीं मातरं शिवं वासयने कुले आप्रां पुष्करणीं पुष्पसुवर्णामेवान्नीं सूर्यावरणै लक्ष्मीं जातवेदो मामः आप्रां यष्करणीं यष्टिन्मिङ्गलां पक्वान्नीं चन्द्रावरणै लक्ष्मीं जातवेदो मामः लक्ष्मीमनवगामिनीं यस्यावरण्यं प्रभुलिङ्गामूलास्योष्मानन्दयं प्रजानः यशुजप्रयदो भूत्वा विभयादाचमन्मः श्रीकामस्रदन्तमेव तन्नो लक्ष्मी प्रचोदयात् कमले कमलार्गे प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। प्लवनाम संवत्सरे उत्तरायणे वसन्तऋतौ चैत्रमासे शुक्लपक्षे अद्यपाघ्न्यां द्यवासरे शुभवासरे भौमवासरे शुभयोगे शुभकर्ण एवं गुण विशेषेण विशिष्टायां शुभति अखिलाण्डकोटिब्रह्माण्डनायकस्य वेदवेदात्मकस्य
जगत्कुटुम्बिन जगद्रक्षणात् अवतीर्णस्य लोककल्याण लोकसंरक्षणार्थं संपूर्ण कृपाकटाक्ष सिद्ध्यर्थं धर्म संस्थापनार्थं यजमानस्य गृहे सकल सन्मंगल अवाप्त्यर्थं धनकनक वस्तुवाहनादि पुत्र पौत्रादि समृद्ध्यर्थं अष्टलक्ष्मी अष्टैश्वर्य प्राप्त्यर्थं रामचंद्रस्वामी प्रसादेन मनश्शांति योग्यता सिद्ध्यर्थं यदा सिद्धि श्रीरामचंद्रस्वामी देवता वसंत नवरात्रोत्सवांगत्वेन अभिषेकानन्तरं यदा सिद्धि सर्वसेवां गर्भकरिष्ये अष्टोत्तरनामार्चनं नीराजनं मंत्रपुष्पांजलि सेवा శ్రీరామ రామ రామేంద్ర రమే రామే అందరూ కూడా మనసులో ఒక్కసారి గోత్రము పేరు నక్షత్రము అందరి ఇంటి వాళ్ళందరూ పేరు చెప్పుకోండి మళ్ళీ ఒక్కసారి శ్రీమాన్ శ్రీధ గోత్రోద్భవస్య నక్షత్రయాతస్య సహ కుటుంబానాం స పరివారం క్షేమ స్థైర్య వీర్య విజయ భయ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మ అర్థ కామ్య మోక్ష चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं रामचंद्र स्वामी देवता प्रीत्यर्थे यदा सिद्धि रामार्चनार्थं कर्म करिष्येत ओम श्रीरामाय नमः रामभद्राय नमः रामचंद्राय नमः शाश्वताय नमः राजीवलोचनाय नमः श्रीमते नमः राजेन्द्राय नमः रघुवंशवाय नमः जानकीवल्लभाय नमः देवाय नमः जितामित्राय नमः ज्ञानप्रदाय नमः मित्रप्रियाय नमः दाताय नमः स्नेहास्त्राय तत्पराय नमः वारिप्रमदाय नमः वाणीमाय नमः दशव्रताय नमः व्रतधराय नमः सदा हमर आश्रयाय नमः कौतलेयाय नमः घरध्वंस नमः विनाशकरणाय नमः रघुनंदन खंडनाय नमः सत्पताल प्रहीते नमः दशग्रीवशिरोहराय नमः जामदग्न नमः तत्पत्रणाय नमः कामिकांताय नमः नमः वेदात्मने नमः भवरोगस्य भीषणाय नमः दूषणकृष्णोत्रे नमः ब्रह्मोत्रे नमः करुणात्माय नमः कृष्णदाय नमः विनोकरक्षदाय नमः हरियाशापशनाय नमः शिवाय नमः चित्रकूटसमस्त्राय नमः जयन्तत्राणाय नमः सूत्रापुत्रसेविताय नमः मायामारीकहन्त्रे नमः महादेवाय नमः महादेवाय नमः आदिपुरुषाय नमः परमपुरुषाय नमः महापुरुषाय नमः अनंत गुण गंभीराय नमः धीरोधार्थ गुणोत्तराय नमः परमात्मने नमः परब्रह्मणे नमः सच्चिदानंद विग्रहाय नमः परमेश्वराय नमः परमेश्वराय नमः पराकाशाय नमः परमेश्वराय नमः मूलरामचंद्र देवताय नमः दिग्विजय रामचंद्र देवताभ्यो नमः लक्ष्मी नारसिंहाय नमः लक्ष्मी वेंकटेशाय नमः गोपाल कृष्ण देवताभ्यो नमः भावाय रामार्चन स्तोत्र पुष्पार्चन पूजां समर्पयामि धूपं ओम वनस्पत्युद्भवे दिव्ये नानागन्धैः सुसंयुतः आत्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपोऽयं प्रतिगृह्यताम् दीपं दर्शयामि अखंड दीपाराधनं करिष्ये नवरात्र महोत्सवांगत्वेन वसंत नवोत्सवांगत्वेन रामचंद्र स्वामी जन्मदिन पर्यन्तम् अखंड दीपाराधना कीर्तवर्तिष्ये दीपज्योतिर्युक्तात्मक महागणपति प्रार्थना करिष्ये भक्तवृंद महाकाय सूर्यकोटि समप्रभा देव सर्वकार्येषु सर्वदा महागणाधिपतिः प्रार्थना पूर्वक नमस्कारः समर्पयामि गणेश भगवान् की जय धूपमाग्रापयामि दीपं दर्शयामि दीपं ओम दीपदानमेरो वक्रं निरुद्धमः
जीवनं च दिशो दिशा समर्पयामि नैवेद्यम् रामचंद्राय जनकराय मनोहराय वामकाधीष्टदाय महितमङ्गलम् मङ्गलम् रामचंद्र भगवान की जय, पवन सुत हनुमान की जय, श्री रमण गोविंदा।
विश्वनारायण देवमक्षरं परमं पदं विश्वं परमां नित्यं विश्वनारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वोपदेवते परिविश्वस्यात्मेश्वरमूषाश्वरमूषमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायण परः नारायण परं ब्रह्म तत्त्वन्नारायण परः नारायण परो ध्याता ध्यानं नारायण परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिः सर्वं व्याप्य नारायणस्यः अनन्तमं वेत्तलिगं समुद्रेऽन्तं विश्वजम्बुवम् अन्नगोढक्रीडानमृतेत्याप्यलोकम् अनो विश्यादिस्यान्तेनाभ्यामुपतिष्ठति प्राणमालाकुलं भाति विश्वस्यायतनं माग सन्तरमोशिलाविष्टं मध्याः कोशन्निमं तस्यान्ते शिलगो सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानक्षिरविश्वाचिरविश्वतोमुखः सोऽप्रमोद्विग्नः मकरं कविः तियगोर्ध्वमदशाय लक्ष्मयस्तस्रन्सदाः मावाल्नमस्तकः पञ्चशकानीयोर्वाव्यवस्थः नीलयोर्धमस्तात् विद्युल्लेखे वास्वरः नीवारशोकवत्तं पीताभासकनोपमा तस्यादिकाया मध्ये परमात्मा विवस्त्रः स ब्रह्म सचिवत्सहितेन्द्रसोऽक्षरः परमस्वराय ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरोर्नमः अन्तश्चरभूतेषु ग्रहायां विश्वमूर्तिषु संयज्ञस्वविहर्षायस्वमिन्द्रस्वगुरुन्द्रस्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिः अन्तरावाभोज्योतिरसोमृतं ब्रह्मभूर्भुवस्वरो राजाधिराजाय प्रदय्यदायिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणोर्दाहु कुबेराय वै श्रवणाय ओम स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं आरमेज्यं राज्यं महाराज्यमारिवर्तमयं समन्तवर्याय स्यात् सार्वभौमस्तार्वायुषः आविच्यस्य कामप्रिय विश्वेरेमा सभासतेति अदैनं कृष्णवे शरण्यर्पवदे यज्ञो वै विष्णुः यज्ञ एवान्तरप्रतिष्ठते श्रोत्रं गृहोदे विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मीः प्रचोदयात् विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् विद्महे रामभद्रे च धीमहि तन्नः सीता प्रचोदयात् विद्महे ऊर्मिला प्रियाय धीमहि तन्नो लक्ष्मणः प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात् तन्नो नरसिंहः प्रचोदयात् तन्नो गरुडः प्रचोदयात् तन्नो दत्तात्रेयः प्रचोदयात् तन्नो अग्निः प्रचोदयात् ईश्वर सर्वभूतानां ब्रह्मा शिवो मे अश्रुतः शिवो नमस्कारान् समर्पयामि मन्त्रपुष्पाञ्जलिं समर्पयामि चित्रमाच्छादयामि चामराभ्यां बीजयामि नृत्यं समर्पयामि गीतं श्रावयामि गीतं श्रावयामि श्रीराम जय जय सीता मनोहर कारुण्य सागर कोटि मन्मधुरैन साटियानी सोगसु कोटि मन्मधुरैन साटियानी सोगसु नाटियुन्नति मदि ఏటికి శ్రీ రఘురామ శ్రీరామ జయ జయ సీతా మనోహర కారుణ్య సాగర నిర్వేద కాపీన
जय सीता मनोहर करुण्य सागर करुणा निधे मां पाली श्रीराम गोपालक सोम मां पाली श्रीराम गोपालक सोम कापाड समयमिदे पाहि मां श्रीराम जय जय सीता मनोहर करुण्य सागर करुणानिधे जय श्रीमन्नारायण रामायण आदूरामनोमनादिगमनं रत्वाभृतङ्काञ्जनं वैदेहीहरणं चिदायुमरणं सुग्रीवसम्भाषणं वालीग्रहणं समुद्रतरणं लङ्कापरिदानं पश्चाद्रावणकुम्भकर्णानं यदत्रिरामायणं आदौ देवकी देवी गर्भजननं गोविन्दवर्धनं मायाभूतजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदन कौरवादिहरणं कुन्तीरसम्पादनं भागवतं पुराणगलितं श्रीकृष्णलीलामृतं वन्दे नमः मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दना यत्पूजितं मया देव परिपूर्णं ददातु मे संकल्पितापूर्वसंकल्पितानुसारेण श्री